त्वामेकधा गुरुमरुत्पुरनाथ वोढुं गाढाधिरूढगरिमाणमपारयन्ति। माता निधाय शयने किमिदं बतेति ध्यायन्त्यचेष्टत गृहेषु निविष्टशङ्खा। तावद्विदूरमुपकर्णितघोरघोष व्याजृम्भिपांसुपटली परिपूरिताश। वात्या वपुः सखिलदैत्यवरस्तृणावर्ताख्यो जहार जनमानसहारिणं त्वाम्। उद्धामपांसुतिमिराहतदृष्टिपाते द्रष्टुं किमप्यकुशले पशुपाललोके। हा बालकस्य किमिति त्वदुपान्तमाप्ता माता भवन्तमविलोक्य भृशं रुरोद। तावत् स दानववरोऽपि च दीनमूर्ति भावत्कभारपरिधारणलूनवेग सङ्कोचमापतदनुक्षतपांसु घोषे व्यतायत भवज्जननी निनाद। रोदोपकर्णनवशादुपगम्य गेहं क्रन्दत्सुनन्दमुखगोपकुलेषु दीन। त्वां दानवस्त्वखिलमुक्तिकरं मुमुक्षुस्त्वयि अप्रमुञ्चति पपात वियत्प्रदेशात्। रोदाकुलास्तदनुगोपगणा बहिष्टपाषाणपृष्ठभुवि देहमतिस्थविष्टं प्रैक्षन्त हन्त निपतन्तममुष्य वक्षस्य क्षीणमेव च भवन्तमलं हसन्तम्। ग्रावप्रपातपरिपिष्टगरिष्टदेहभ्रष्टासु दुष्टदनुजोपरिदृष्टहासम् आघ्नानमम्बुचकरेण भवन्तमेत्य गोपादधुर्गिरावर गिरिवरादिव नीलरत्नम्। एकैकमाशु परिगृह्य निकामनन्दन्नन्दादिगोप परिरब्धविचुम्बिताङ्गम् आदातु कामपरिशङ्कितगोपनारी हस्ताम्बुजप्रपतितं प्रणुमो भवन्तम्। भूयोऽपि किन्नु प्रणुमः प्रणतार्तिहारी गोविन्द एव परिपालयतात्सु तन्न इत्यादिमातरपितृप्रमुखैस्तदानीं सम्प्रार्थितस्त्वदवनाय विभो त्वमेव। वातात्मकं दनुजमेव मयि प्रधुन्वन् वातोद्भवान् मम गदान् किमु नो धुनोषि किं वा करोमि पुनरप्यनिलालयेश निःशेषरोगशमनं मुहुरर्तये त्वाम्।